अथ श्री गोपाल सहस्त्रनाम स्तोत्र प्रारंभः। ओम क्लीं देवः कामदेवः कामबीज शिरोमणिः श्री गोपालो महीपालः सर्ववेदांग पारगः धरणीपालको धन्यः पुंडरीकः सनातनः गोपतिर्भूपति शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः कुः भर्ता हर्ता वारः मूर्तिमान् नारायणो ऋषिकेशो गोविंदो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविंदो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्षः पुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधि श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापति कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियपतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा सञ्जात सम्प्रीति राधा कामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोक विनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपी करुणानिधिः कोलाहलो हलिहाली हेली हरधर प्रियः राधामुखाब्ज मार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणीयो जरासन्धवधो मलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपतो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रृगालः मम घोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जरा व्याधि विघातकः द्वारकावास तत्त्वज्ञो हुताशण वरप्रदः यमुना वेग संहारी नीलांबरधर प्रभु विभूषणासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनीभूतो वमनो वमनारुः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामभद्रा वैषमी भक्तानुकारी भगवान् केशवो चलधारकः एशिया मधुवा मोही वृषासुर विघातकः अघासुर विनाशी च पूतना मोक्षदायकः उपजा विनोदी भगवान कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्प कोटि लावण्यश्चंद्र कोटि सुशीतलः रवि कोटि प्रतीकाशो वायु कोटि महाबलः ब्रह्मा ब्रह्मांड कर्ता च कमला वांछित प्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरंदरः सौभाग्याधिक चित्त
भक्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषण वरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः करदूषण संहारी साकेत पुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधोमरः माधवो मधुहा माध्वी माध्वी को माधवो मधु मुञ्जाटवी गाहमानो धेनुकारिर्धरात्मजः वंशीवट विहारी च गोवर्धन वनाश्रयः तथा तालवनुद्देशी भाण्डीरवनशङ्खः तृणावर्त कथाकारी वृषभानु सुतापति राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजितः क्रीडाकमलसन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुः कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः विश्वः पर्वतो ग्रामो नदी पवन वल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदा शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्य करो रामी त्रिरामी वनजोजयः फाल्गुनः फाल्गुनसखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसरो भामो भामको भ्रामको हरि सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभु महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालन्धर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावैश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामस सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयोऽमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु सचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः भारतः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपि कालः काली दमनकारकः उपजा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखः श्रीधः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसार तारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वणिवनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशनः रुक्मिणी हरण प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः प्रशास्ता प्रशास्ता मेघनादः ब्रह्मण्य देवो दीनानाम् उद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्ण समस्त प्रियकारकः
नंदो नंदी महानंदी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मार्की शाकी वटः पिप्पलकः कृति विलिक्षः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो नीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधी समुद्रोब्धीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः यो दिवो दिवसो दिव्यो भव्यो भावी भयापः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान विलासी साहसी सर्वी गर्वी गर्वित लोचना मुरारिर्लोक धर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी याम विधायकः वंसुली पांसु पाण्डुरर्जुन वल्लभः ललिता चंद्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरीवन सम्प्रीतो व्यासः सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रीदा श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परन्धाम देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेद वेद्यो दयानिधि भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापति देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पति अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूत सन्निभः कलाक्षयश्च सर्वज्ञः कमलारूप तत्परः ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराण पुरुषः श्रेष्ठः शङ्खपाणि सुविक्रमः अनिरुद्धश्चक्ररथः शारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारीन्द्रकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभु प्राज्ञो प्रत्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमे आत्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्र कीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रह मन्दस्मिततमो गोपो गोपिका परिवेष्टितः कुल्लारविन्द नयनश्चाणुरान्ध्रनिषूदनः इन्दीवरदलश्यामो बरही बरहावतंसकः मुरलीनिरदाह्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रुयुगलः सुललाटकः अम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्त जगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधा मन्मथवैभवः गोपनारी प्रियो दान्तो गोपी वस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम् सृष्टि संरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेय प्रियो दैत्य भीकरश्चैन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मणी रमणः सत्यभामा
जाम्बवती प्रियः मित्रवृन्दानाग्नजिति लक्ष्मणा समुपासितः सुधाकर कुले जातोऽनन्त प्रबल विक्रमः सर्वसौभाग्य सम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुता नाथो लीला मानुष विग्रह सहस्रषोडश स्त्रीशो भोगमोक्षैकदायकः वेदांत वेद्यः संवेद्यो वैद्यो ब्रह्मांड नायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राण परायणः सर्वज्ञ सर्वसुलभ सर्वशास्त्र विशारदः षड्गुणैश्वर्य संपन्नः पूर्णकामो धुरन्धरः महानुभाव कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्ध सात्विक विग्रह असमानः समस्तात्मा शरणागत वत्सलः उत्पत्ति स्थिति संहार कारणं सर्व कारणम् गंभीर सर्वभावज्ञ सच्चिदानंद विग्रह विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रत सत्यसंज्ञ सर्वधर्म परायणः आपन्नार्ति प्रशमनो द्रौपदी मानरक्षकः कंदर्प जनकः प्राज्ञो जगन्नाटक वैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्य प्रदायकः तमघोष सुतद्वेषी बाण बाहु विखंडनः भीष्म भक्ति प्रदो दिव्यः कौरवान्वयनाशनः कौन्तेय प्रिय बन्धुश्च पार्थ स्यन्दन सारथी नारसिंहो महावीरः स्तम्भजाथो महाबलः प्रहलाद वरद सत्यो देव पूज्यो भयंकरः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्र वरद स्वामी सर्वदेव नमस्कृतः शेष पर्यंक शयनो वैनतेय रथो जयी अव्याहत बलैश्वर्य संपन्नः पूर्ण मानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत पंकजावासो योग माया समन्वितः नादबिन्दु कलातीतश्चतुर्वर्ग फलप्रदः सुषुम्ना मार्ग संचारी देहस्यांतर संस्थितः देहेन्द्रिय मनः प्राण साक्षी चेतः प्रसादकः सूक्ष्म सर्वगतो देहि ज्ञान दर्पण गोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञ शांतो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभु सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्द घनीभूतो गोपवेशधरो हरे कलाप कुसुम श्यामः कोमलः शान्त विग्रह गोपाङ्गनाव्रतो नन्तो वृन्दावन समाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामिनी जारश्चोर जार शिखामणि परञ्ज्योति पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटि महामन्त्र शेखरो देवशेखरः विज्ञान ज्ञान संधानस्तेजो राशिर्जगत्पतिः भक्तलोक प्रसन्नात्मा भक्तमन्दार विग्रह भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यो भक्तलोक शिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताभौगनिकन्दना अपार करुणा सिन्धु भगवान् भक्त तत्परः अपार करुणा सिन्धु भगवान् भक्त तत्परः। जय जय श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्त्रनाम स्तोत्रम की जय जय। श्रीतहारि